व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशुभः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। अत्र अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रस्य व्याख्यानं साम्प्रतं प्रचलति। एतत् सूत्रं प्राधान्येन प्रायः व्याकरणस्य समेष्वपि ग्रन्थेषु सम्यक्तया व्याख्यातं, किन्तु यद् व्याख्यानं तेषु ग्रन्थेषु वर्तते तत्सर्वमपि भाष्यानुसारमेव। अस्माद्धेतु सर्वेषां ग्रन्थेषु सर्वेषां ग्रन्थानां यत् एतत्सूत्र सम्बन्धि व्याख्यानं तस्य मूलं महाभाष्यमेविति कृत्वा महाभाष्ये एतस्य विचारः अतीव शोभनः वर्तते। अत्र विचारः यः भवति, पूर्वदिने अप्रत्ययः इति किम् इति विषये विचारः सञ्जातः। तत्र समाधानं विहितं यत् अप्रत्ययः इत्यस्य आवश्यकता नास्ति। कृत्तद्धित समासास्य इति सूत्रे यत् कृत्तद्धितग्रहणं कृतं वर्तते तेन ज्ञायते यत् प्रत्ययान्तेषु चेत् प्रातिपदिकसंज्ञा या प्रत्ययान्तानां चेत् प्रातिपदिकसंज्ञा तर्हि कृदन्तानां तद्धितान्तानामेव भवति, नान्येषां प्रत्ययान्तानाम् इति वक्तुं शक्यते। तेन अप्रत्ययग्रहणाभावेऽपि प्रत्ययान्तानां कृत्तद्धितभिन्नानां तत्र प्रातिपदिकसंज्ञा भवितुमर्हेत्, अतः प्रत्ययग्रहणम् अनावश्यकमेव। एवं रूपेण अयं विचारः पूर्वदिने सञ्जातः। अधुना भाष्यकारः अप्रत्यय इति विषये अपरं प्रयोजनं प्रदर्शयति। कथयति अर्थवत्यनेकपदप्रसङ्गः। अर्थवत् इति प्रातिपदिकसंज्ञायाम् अनेकस्य पदस्य प्रातिपदिकसंज्ञा प्राप्नोति। यतोहि अर्थवत् शब्दस्वरूपं प्रातिपदिकसंज्ञं स्यात् इति स्वरूपमस्ति। तद्विशेषणं वर्तते अधातुरिति अप्रत्यय। तेन धातु भिन्नं प्रत्यय भिन्नं अर्थवत् शब्दस्वरूपं प्रातिपदिकसंज्ञं स्यात् इति तस्य अर्थः पूर्वदिने तत्र कथितः वर्तते। अत्र वार्तिककारः कथयति अर्थवति अनेकपदप्रसङ्गः। अर्थवत् ग्रहणेन तत्र अनेकपदानामपि प्रातिपदिकसंज्ञा भवितुमर्हेत्। यतोहि यदा अवयवः अर्थवान् तर्हि समुदायोऽपि अर्थवान् भवति। अर्थवति प्रातिपदिकसंज्ञाम् अनेकस्यापि पदस्य प्रातिपदिकसंज्ञा प्राप्नोति। यथा दशदाडिमानि, षड्पूपाः, कुण्डमजाजिनं, पललपिण्डः, अधरोरुकमेतत् कुमार्याः, स्फयकृतस्य पिता प्रतिशीन। तो ते पद समुदायः सन्ति।
यथा प्रथमः पदसमुदायः दश दाडिमानि षट्, द्वितीयः षड्पूपाः, कुण्डमजानिनं, पललपिण्डः, अधरो रुकमेतत्कुमार्याः, स्फयकृतस्य पिता प्रतिशीन। एवं एतेषु स्थलेषु सर्वेषु अत्र ये पदसमुदायाः एवं भूताः सन्ति तेषामपि अर्थत्वात् यतोहि एतत् समुदाय घटकं यत्पदं तत्तु अर्थवत् वर्तत एव इति कृत्वा अर्थवतां समुदायः अत्र दशदाडिमानि षड्पूपाः एवं भूताः एते समुदायाः सन्ति पदसमुदायाः एतेषामपि अर्थवत्वात् प्रातिपदिकसंज्ञा भवितुमर्हति। तत्र कारणम् इत्थं भवति अयं दशदाडिमानि यः समुदायः षड्पूपाः इति समुदायः, कुण्डमजानिनम् इति समुदायः, पललपिण्डः इति समुदायः, अधरोरुकमेतत् कुमार्याः एतत् समुदायः, स्फयकृतस्य पिता प्रतिशीनः इति समुदायः। धातुभिन्नः, प्रत्ययभिन्नः। यतोहि प्रत्ययग्रहणे तदादेः तदन्तस्य ग्रहणं भवति। तो तदादेः तदन्तस्य ग्रहणात् अयं दशदाडिमानि इति समुदायः, षड्पूपाः पूपाः इति समुदायः, अयं समुदायः तत्र प्रत्ययान्त तदादिः नास्ति। कथं नास्ति? यथा अत्र विचारयन्तु दशदाडिमानि इत्यत्र अत्र विभक्ति वर्तते जश् विभक्ति। जश् विभक्ति कस्मात् विहिता वर्तते? दाडिम शब्दात्। तत्र जस् विभक्तेः यः प्रकृतिः या प्रकृतिः भवति दाडिम इति, सा प्रकृतिः एतस् समुदायस्य आद्यवयवा नास्ति। फलतः अयं समुदायः दशदाडिमानि इति प्रत्ययान्तदादि भिन्नः भवति, प्रदान्तदादिर्न भवति। एवमेव अन्येपि ये समुदायाः ते प्रत्ययान्तदादि भिन्नाः सन्ति, अतः प्रत्ययान्त भिन्नाः। एवमेव धातु भिन्नाः, अर्थवत् शब्दस्वरूपं तादृशः समुदायः भवति इति कृत्वा एतेषां प्रातिपदिकसंज्ञा भवितुमर्हति। भाष्यकारः कथयति अयं समुदायः अर्थवान् नास्ति। अत्र समुदायः अर्थवान् नास्ति इति कथनस्य किं तात्पर्यम्? समुदायस्तु अस्ति, समुदायघटकानि यानि पदानि सर्वाणि पदानि अर्थवन्ति वर्तन्ते, तत् समुदायो अर्थवान् भवतु नाम। तत्र कारणं भवति येषां पदानां समुदाये समन्वयः भवति, समन्वयानां तत्र अन्वयः भवति प्रत्येकम्। यथा देवदत्तः ग्रामं गच्छति इति समुदायः, अत्र देवदत्तः ग्रामं गच्छति इत्यत्र देवदत्तः कर्तृत्वेन, ग्रामशब्दः कर्मत्वेन तत्र गमनक्रियायाम् अन्वेति। अतः गमनक्रियापि तत्र तिङर्थः यः वर्तते कर्तृरूपः, तत्रापि अभेदेन कर्तृपदार्थस्य अन्वयः भवति। अन्ये तेषां तत्र व्यापारजनकत्वेन तत्र व्यापारे अन्वयः भवति। एवं कर्तृवृत्ति देवदत्ताभिन्नैककर्तृकः ग्रामकर्मकः उत्तरदेशयोगानुकूलव्यापारे एवं शाब्दोदं भवति। तेन एतद् वाक्यम् अर्थवत् जायते। किन्तु दशदाडिमानि इत्यत्र दश शब्दः कस्यचित् अन्यस्य वाक्यस्य, दाडिमानि इति वाक्यम् इति पदं कस्यचित् अन्यस्य वाक्यस्य। यथा पुस्तकानि दश दाडिमानि खादय, एतद् वाक्यं भवति। यदा इति वाक्यद्वयम्, अत्र
क्रमेण लिख्यते तत्र दश दाडिमानि इति पदद्वयं तत्र सामीप्यात् उभयोः स्वरूपं तत्र आगन्तुमर्हति। तो अत्र दश शब्दस्य पुस्तकानि इति पदेन अन्वयः, दाडिमानि इति पदस्य भक्ष्य इति क्रियायाम् अन्वयः, किन्तु दश इति पदस्य दाडिमानि इति पदेन सह न कश्चन अन्वयः। अतः अनन्वितः अयं पदसमुदायः। अनन्वितत्वात् अत्र अर्थवत्ता नास्ति इत्यर्थः। अतएव भाष्यकारः कथयति समुदायः अत्र अनर्थकः, अर्थात यस्मिन् पदसमुदाये परस्परं पदानां कश्चन अन्वयः नास्ति तादृशः पदसमुदायः अनर्थकः भवति। यथा उदाहरणत्वेन अस्माभिः दशदाडिमानि इति पदसमुदायः दर्शितः। अतः अत्र समुदायस्य अनर्थकत्वात् एतस्य प्रातिपदिकसंज्ञा नैव भवितुमर्हति इति प्रतिपादयति भाष्यकारः। अग्रे वार्तिकं भवति समुदाय अनर्थकः इति चेत् अवयवानाम् अर्थवत्वात् समुदायार्थवत्वं यथा लोके। भाष्यकारः कथयति भवतु नाम अत्र दशदाडिमानि षड्रूपाः एवं भूताः ये पदसमुदायाः ते अनर्थकाः सन्तु भवतु नाम, किन्तु दश इति शब्दः किं सार्थकः न वा, दाडिमान् इति शब्दः सार्थकः न वा, एवं षड् इति शब्दः सार्थकः न वा, एवं भूताः ये शब्दाः तत्तत् समुदाय घटकाः सन्ति ते प्रत्येकम् अर्थवन्तः सन्ति। फलतः अर्थवत् समुदाय यथा अर्थवत् समुदायः अर्थवान् यः समुदायः सोऽपि अर्थवान् भवति अवयवस्य अर्थवत्वात्। तो समुदायो अनर्थकः किन्तु अवयवार्थवत्वात् समुदायार्थवत्वम्, अवयवानाम् अर्थवत्वात् समुदायस्यापि अर्थवत्ता तत्र स्वीक्रियते। अत्र किं प्रमाणं? लोकः प्रमाणम्। समुदाय अनर्थकः चेत् अवयवार्थवत्वात् समुदायस्य अर्थवत्वम्, अवयवैः अर्थवद्भिः समुदायः अर्थवन्तः भवन्ति, अर्थवद्भिः शब्दैः समुदायः अपि अर्थवन्तः भवन्ति। यथा लोके तद् यथा लोके उदाहरणं प्रदर्शयति भाष्यकारः। आढ्यम् इदं नगरं गोमत् इदं नगरम्, एतद् वाक्यं वर्तते। प्रायः नगरे ग्रामे वा सर्वे जनाः आढ्याः न भवन्ति, केचन एव आढ्याः भवन्ति। एवमेव अनेके जनाः गोमन्तः न भवन्ति, केचन एव गोमन्तः भवन्ति। किन्तु बाहुल्येन व्यपदेशः भवन्ति इति कृत्वा आढ्यम् इदं नगरं गोमत् इदं नगरम् इति प्रयुज्यते। अधुनापि ग्रामे तत्र पाण्डेयपुरं, शुक्लपुरं, चतुर्वेदपुरम् एवं रूपेण तत्र ग्रामाणां नाम वर्तते। तत्र ग्रामभाषायां पूर्वा इति शब्देन व्यवहारः भवति। तत्रत्याः ग्रामीणाः सर्वेपि पाण्ड्यास्पदाः, शुक्लास्पदाः, चतुर्वेदास्पदाः वा न भवन्ति, केचन अन्येपि भवन्ति। पञ्चकारुकः ग्रामः सर्वेपि भवन्ति ग्रामे, किन्तु बाहुल्यात् व्यपदेशः भवति। एवमेव अत्रापि यद्यपि सर्वे पदशब्दाः अर्थवन्तः न भवन्ति, किन्तु प्रायेण सर्वे तत्र सर्वे समुदाये यद्यपि अर्थवन्तः न भवन्ति, किन्तु पदानाम् तत्र समुदायघटकानि यानि पदानि तानि अर्थवन्ति सन्ति इति कृत्वा अर्थवत् समुदायः यः वर्तते सोऽपि अर्थवान् भवति अनया रीत्या लोकव्यवहारेण।
यथा लोके इत्युच्यते। लोके च अवयवाः एव अर्थवन्तः न समुदायः। लोके अवयवाः ही अर्थवन्तः भवन्ति। अतश्च अवयवाः अर्थवन्तः न समुदायः। यतोहि अर्थवन्तः अवयवाः भवन्ति, अतः समुदायः अर्थवन्तः न भवन्ति। यस्य हि यद्द्रव्यं भवति स तेन कार्यं करोति। यस्य पार्श्वे यद्द्रव्यं भवति तेन द्रव्येण सह तत्कार्यं करोति। यस्य च गावो भवन्ति स तासां क्षीरं घृतम् उपभुङ्क्ते। यस्य गावः न भवन्ति सः तत्र तासां क्षीरं घृतम् भोक्तुं समर्थः न भवति। एवमेव ये पदार्थाः येषां पार्श्वे भवन्ति तासां पदार्थानाम् उपयोगं ते जनाः कुर्वन्ति। एवमपि अन्यैरपि एतद् द्रष्टुम् अपि अशक्यं। येषां पार्श्वे नास्ति तद्द्रव्यं ते जनाः तं पदार्थं द्रष्टुमपि समर्थाः न भवन्ति। फलतः अत्र यद्यपि लोके अवयवानाम् अर्थवत्त्वात् समुदायः अर्थवत्ता दृश्यते, परन्तु लोके उभयेपि स्वरूपं दृश्यते। तत्र स्वरूप उभयमपि स्वरूपं दृश्यते। प्रायः अवयवाः एव अर्थवन्तः न समुदायः इति तत्रापि भिन्नः तत्र दृष्टान्तः अत्र भगवता भाष्यकारेण प्रदत्तः वर्तते। अतएव अत्र कश्चन विचारो भवति। एकः पक्षः अवयवानाम् अर्थवत्ता समुदायस्य अर्थवत्त्वम्, एकः पक्षः अवयवानाम् अर्थवत्त्वेऽपि समुदायस्य नार्थवत्त्वम्। फलतः पक्षद्वयस्य सत्त्वात् जिज्ञासा भवत्येव कः पक्षः ज्ञायात्। अतएव भाष्यकारः अत्र पृच्छति का तर्हि इयं वाचो युक्तिः आढ्यमिदं नगरं गोमत इदं नगरम्। अर्थात यत् इयं प्रसिद्धि वर्तते, केचन एव जनाः तस्मिन् नगरे आढ्याः भवन्ति, न सर्वे। केचन एव जनाः गोमन्तः भवन्ति, न सर्वे। तथापि आढ्यमिदं नगरं गोमत इदं नगरम्। आढ्याः सन्ति यस्मिन् ग्रामे तत् आढ्यं नगरं, गोमन्तः सन्ति यस्मिन् ग्रामे तत् गोमत इदं नगरम्। एषः व्यवहारः कथं सिद्धः स्यात् इति प्रश्नः उच्यते। एषैषा वाचयुक्तिः। अर्थात् अयं व्यवहारः यः प्रयुक्तः वर्तते तत्र कारणं भिन्नं वर्तते। किञ्च तत्कारणं भाष्यकारः प्रस्तौति। इह तावत् आढ्यम् इदं नगरम् इति अकारः मत्वर्थीयः। अर्थात एतस्मिन् वाक्ये गोमत इदं नगरम् आढ्यम् इदं नगरम् इत्यत्र आढ्याः सन्ति अस्मिन् तत् आढ्यम् अर्ष आदिभ्यो अच् इति सूत्रेण मत्वर्थीयः अच् प्रत्ययः तेन आढ्यम् इति स्वरूपं भवति। भवतु नाम आढ्याः अस्मिन् सन्ति तदिदम् आढ्यम् इति भवितुमर्हति। किन्तु गोमत इत्यस्य स्वरूपं कथं स्यात्? गोमन्तः सन्ति यस्मिन् नगरे तत् गोमत इदं नगरम्। अत्र तु चेत् अप्रत्ययः स्यात्। गोमतम् एतत् नगरं स्यात्। गोमत नगरम् इति कथं प्रयोगः स्यात्? अत्रोच्यते अत्र तु अयं
गोमत इति शब्दः गोमिदं नगरम् इत्यत्र यद्यपि मत्वर्थीयः भवति, किन्तु मत्वन्तात् मत्वर्थीयस्य अच प्रत्ययस्य तत्र लोपः भवति। भाष्यकारः स्वयमेव कथयति, इह तावत् आढ्यम् इदं नगरम् इति अकारो मत्वर्थीयः, आढ्याः अस्मिन् सन्ति तत् इदम् आढ्यम् एवं रूपेण साधितम् अत्र अच प्रत्ययः भगवता भाष्यकारेण साधितः। गोमत इदं नगरम् इत्यत्र मत्वन्तात् मत्वर्थीयः लुप्यते, मत्वर्थीयः प्रत्ययः भवति किन्तु तस्य लोपः जायते। तो अवयवधर्मस्य समुदाय आरोपात् अत्र इह मुख्य अर्थवत्ते संभवति उपचरितः उपचरितस्य आश्रयः तत्र उचितः नास्ति इति भाष्यकारः प्रतिपादयति। अर्थात गौणमुख्ययोः मुख्ये कार्यसम्प्रत्ययः यदा मुख्य व्यवहारेण कार्यं सिद्ध्यति तत्र गौणव्यवहारः न करणीयः इत्यर्थः। यत्र च मुख्येन व्यवहारः न सम्भवति तदैव तत्र आरोपितस्य गौणस्य व्यवहारः करणीयः भवति। एवं रूपेण भगवता भाष्यकारेण अत्र समाहितं यत् एवं भूताः ये समुदायः सन्ति ते अनर्थकाः भवन्ति इति कृत्वा तेषाम् अनर्थकत्वात् प्रातिपदिकसंज्ञा न भवितुमर्हति, यतोहि अर्थवत् शब्दस्वरूपस्य तस्यैव प्रातिपदिकसंज्ञा जायते। भाष्यकारः अग्रे विचारयति, एवमपि वाक्यप्रतिषेधोऽर्थवत्वात् यद्यपि अनर्थकः पदसमुदायः प्रातिपदिकसंज्ञा विषये वारितः अनर्थकत्वात्, किन्तु यद्वाक्यं भवति तत्तु अर्थवत् भवति। यथा पूर्वम् अस्माभिरुक्तं देवदत्तः ग्रामं गच्छति, कृष्णः फलं खादति, गाश्चारयति, एवं भूतानि यानि वाक्यानि तानि सर्वाणि अर्थवन्ति सन्ति इति कृत्वा अर्थवत्वात् तेषां प्रातिपदिकसंज्ञा भवितुमर्हति। तच्च वाक्यं धातुभिन्नमपि वर्तते, प्रत्ययभिन्नमपि वर्तते, प्रत्ययान्तभिन्नमपि वर्तते। अतः अत्र प्रातिपदिकसंज्ञा वाक्यस्य भवितुमर्हति। यथा वार्तिककारः कथयति, वाक्यप्रतिषेधः अर्थवत्वात्, अर्थात वाक्यस्य प्रातिपदिकसंज्ञा विषये प्रतिषेधः करणीयः वाक्यस्य प्रातिपदिकसंज्ञा मा भूत् इति। यतोहि वाक्यस्य अर्थवत्वात् तस्य प्रातिपदिकसंज्ञायाः प्राप्तिर्भवति, अर्थवत्वात् धातुभिन्नत्वात् प्रत्ययान्तभिन्नत्वात् प्रत्ययभिन्नत्वात्। तच्च वाक्यं कीदृशं? देवदत्तः गामभ्याज शुक्लां देवदत्तगामभ्याज कृष्णाम् इति वाक्यद्वयम् अत्र उपस्थापितम् उदाहरणत्वेन। देवदत्तः शुक्लां गाम अभ्याज, देवदत्तः कृष्णां गाम अभ्याज। एतद् वाक्यद्वयं या एवं भूतानि यानि वाक्यानि सर्वाणि अर्थवन्ति सन्ति। तो अर्थवत्वात् एतेषां प्रातिपदिकसंज्ञा भवितुमर्हति। किमर्थम् एतेषां वाक्यानां प्रातिपदिकसंज्ञायाः प्रतिषेधः करणीयः? किं कारणम्? अर्थवत्वात्, अर्थवत् एतद् वाक्यम्, अतः एतेषां प्रातिपदिकसंज्ञा न भवेत् इति कृत्वा कश्चन प्रतिषेधस्य नियमः करणीयः। वाक्यं वा स्यात् यत् एतेषां प्रातिपदिकसंज्ञा न भवति। यतोहि सूत्रद्वारा तु प्रातिपदिकसंज्ञायाः विरोधः नास्ति, सूत्रं तु प्रातिपदिकसंज्ञा कर्तुमर्हत्येव। तर्हि कथं तत्र निषेधः भवितुमर्हति इति प्रश्नः। अतएव भाष्यकारः समाददाति, किमपि एतद् वाक्यं करणीयं येन वाक्यानां प्रातिपदिकसंज्ञा न भवेत् इति। वार्तिककारः तत्र भाष्यकारः कथयति, न वै पदार्थात् अन्यस्य अर्थस्य उपलब्धिर्भवति वाक्ये। वाक्ये किमस्ति? भवान् कथयति वाक्यम् अर्थवत् वर्तते,
किंतु वाक्ये अर्थवत्ता कथं स्वीक्रियते? केवलात् वाक्यात् अर्थप्रतीतिर्न भवति, अपि तु वाक् घटकानि यानि पदानि तेभ्यः अर्थोत्पत्तिर्जायते। पदार्थात् अन्यस्य अर्थस्य उपलब्धिर्न भवति वाक्ये। तो तत्र पदानां यः अर्थः स एव अर्थः संगीभूय वाक्यार्थं कथयति। पदार्थात् अर्थात् यानि वाक्यघटकानि पदानि तेषां च ये अर्थाः तेभ्यः अर्थेभ्यः अतिरिक्तस्य अर्थस्य उपलब्धिर्वाक्ये न भवति इत्यर्थः। अतः भिन्नस्य अर्थस्य अप्रसिद्धत्वात् कथं वाक्यस्य प्रातिपदिक संज्ञा स्यात् इति भाष्यकारस्य आशय। अतः वाक्यस्य प्रातिपदिक संज्ञा न भवितुमर्हति पृथक्तया वाक्यार्थस्य अप्रसिद्धत्वात् तत्र पदार्थेभ्यः अन्यस्य अर्थस्य कस्यचित् भिन्नस्य वाक्येन न प्रतीयते। एतस्मिन् विषये वार्तिककारः कथयति पदार्थादन्यस्य विषयति चेत् पदार्थाभिसम्बन्धस्योपलब्धि अतः तस्मात् प्रतिषेधः। भवतः कथनम् उचितम्। वाक्ये पदार्थात् अन्यस्य अर्थस्य उपलब्धिर्न भवति इति कथनं शक्तं, तत्र उचितमेव। तथापि तत्र यः अर्थः वाक्यात् उपलभ्यते सोऽपि पृथक् पृथक् पदात् नोपलभ्यते। कथम्? यतो हि वाक्येन पदार्थाभिसम्बन्धस्य उपलब्धिर्भवति। तत्र पदार्थानां प्रत्येकं पदार्थानां तत्र तत्र तेन तेन सम्बन्धेन अन्वयः कश्चन भवति। तो अन्वितस्य पदार्थानां अन्वितः यः अर्थः तस्य अन्वितस्य अर्थस्य उपलब्धिर्वाक्येन जायते। स च अर्थः अपूर्वः भवति तस्य च प्रतिपादकं वाक्यमेव जायते। अतः वाक्यमपि अर्थवत् भवति। वैयाकरणरीत्या तु वाक्ये तु शक्तिर्विद्यते। वैयाकरणरीत्या तु वाक्ये शक्तेः सत्त्वात् तत्र शक्तिमत् वाक्यं भवति। अतः अर्थवत् जायते, फलतः तस्य प्रातिपदिकसंज्ञा भवितुमर्हति। अन्येषां दार्शनिकानां मतेन यत्र वाक्ये शक्तिर्नास्ति तदित्यापि पदार्थाभिसम्बन्धस्य उपलब्धिर्वाक्ये जायते इति कृत्वा वाक्ये तस्य रूपमेव तथा भूतस्य अर्थविशेषस्य उपस्थापकत्वात् वाक्यस्य अर्थवत्ता स्वीकर्तुं शक्यते। कथं? तत्र पदार्थाभिसम्बन्धस्य उपलब्धिर्वाक्ये भवति। यथा देवदत्तः गामभ्याज शुक्लाम् इति वाक्यम्। इह देवदत्त इत्युक्ते कर्ता निर्दिष्टः, किन्तु किं कर्म का च क्रिया कश्च गुणः एतस्य निर्देशः नास्ति। गामित्युच्यते चेत् तर्हि कर्म निर्दिष्टं भवति। कर्ता क्रिया गुणः एते च अनिर्दिष्टाः भवन्ति। एवं शुक्लाम् इत्युच्यते चेत् तर्हि गुणः निर्दिष्टः भवति, कर्ता कर्म क्रिया च एताः अनिर्दिष्टाः भवन्ति। एवम् अभ्याज इत्युक्ते क्रिया निर्दिष्टा भवति, कर्ता कर्म गुणः एते च निर्दिष्टाः भवन्ति। तो इत्थं तत्र किन्तु यदा संपूर्णं वाक्यम् उच्यते देवदत्तगामभ्याज शुक्लाम् इति, तो सर्वं निर्दिष्टं भवति। ये इदानीं देवदत्तगामभ्याज शुक्लाम् इत्युक्ते सर्वं निर्दिष्टं। देवदत्त एव कर्ता नान्यः
गामेव कर्म नान्यत अभ्याजेव क्रिया नान्या शुक्लामित्येव गुणः न कृष्णामि। तो येषां पदानां सामान्ये वर्तमानानां तत्र वाक्यार्थः कः वर्तते? अतीव शोभनतया प्रतिपादित भाष्यकारः। येषां पदानां सामान्ये वर्तमानानां यथा देवदत्तः इति सामान्येन देवदत्तस्य कस्यचित् बोधकः भवति। एवमेव तत्र गौः कस्याश्चित् बोधकः गौः इति बोधकं गौः इति पदं जायते। एवं गुणविशेषस्य गुणसामान्यस्य कश्चनपि पदार्थः शुक्लः भवितुमर्हति। एवं गोपदार्थ एते सर्वे शब्दाः तत्र सामान्यर्थे वर्तमाना भवन्ति पृथक्तया। येषां पदानां सामान्ये वर्तमानानां किन्तु वाक्ये किं भवति? विशेषे अवस्थानं भवति। येषां पदानां सामान्ये वर्तमानां यद् विशेषे अवस्थानं, तो विशेष अवस्थानं कुत्र भवति? वाक्ये। अतः विशेषे अवस्थाने सति यः कश्चन नूतनः अर्थः जायते स एव वाक्यार्थः। वाक्यर्थ एतद् लक्षणं भवितुमर्हति सामान्ये वर्तमानानां पदानां विशेषे अवस्थानं वाक्यार्थः इति भाष्यरीत्या एतद् लक्षणं वाक्यार्थस्य भवितुमर्हति। तो एवं रीत्या यदा वाक्यार्थः भवति, वाक्यार्थः प्रसिद्धः भवति, तर्हि वाक्यम् अर्थवज्जायते। अर्थवत्वात् धातुभिन्नत्वात् प्रत्ययभिन्नत्वात् तस्य प्रातिपदिकसंज्ञा भवितुमर्हति। सा प्रातिपदिकसंज्ञा वाक्यस्य न स्यात्। एतदर्थं किञ्चित् प्रातिपदिकसंज्ञा प्रतिषेधकं वाक्यं नूतनं करणीयं। यतो हि सूत्रेण प्रातिपदिकसंज्ञायाः वाक्यस्य वारणं न भवितुमर्हति। तस्मात् प्रतिषेधः अतः प्रतिषेधकरणिति भाष्यकारः प्रतिपादयति। तस्मात् प्रतिषेधः वक्तव्यः। प्रतिषेधानां प्रतिषेधकारकं यत् वाक्यं नूतनं वाक्यं किमपि करणीयम् इत्यर्थः। एवं अत्र भाष्यकारः प्रतिपाद्यते। कैयटः यद् विशेष अवस्थानम् इत्यस्य अर्थं विदधाति पदार्थ संसर्ग रूपे वाक्यर्थः इत्यर्थः। तो संसर्गः वाक्यार्थः इत्यपि वाक्यपदीये वाक्यकाण्डे वाक्यर्थनिरूपण प्रसंगे प्रतिपाद्यते। संसर्गो भी वाक्यार्थः। यथा प्रतिभा वाक्यार्थः संसर्गो भी वाक्यार्थः। स एव वाक्यार्थः अत्र प्रदीपकारेण उच्यते पदार्थ संसर्ग रूपे वाक्यार्थः। अतएव वाक्यमेव मुख्यः शब्दः वाक्यार्थः एव मुख्यः शब्दार्थः। वाक्यमेव मुख्यः शब्दः वाक्यार्थः एव मुख्यः शब्दार्थः। तो सादृश्यत्वान्वयी व्यतिरेको कल्पितौ लाघवार्थमाश्रित्य पद पदार्थ व्यवस्थापनं क्रियते। प्रतिवाक्यं व्युत्पत्त्य संभवात् शाब्द व्यवहार भाव प्रसंगात्। यदा पूर्वं तत्र अन्यत्र प्रतिपादितं विद्यते यत् अर्थावगतिः वाक्यात् भवति व्यवहारे। अतएव केवलम् एकस्मात् पदादपि यत्र अर्थबोधः तत्रापि वाक्यं मत्वैव। अतः एक पदम् अपि वाक्यं भवति। पदमेकं वाक्यम् इति वाक्यनिरूपण प्रसंगे भगवता भर्तृहरिणा प्रतिपादितं वर्तते। यथा कः इत्युच्यमाने अत्र कः अस्ति एवं रूपेण संपूर्णस्य वाक्यस्य लाभः जायते। रामः इत्युक्ते अत्र अहं नामकः जनः अस्मि एवं रूपेण संपूर्णस्य वाक्यस्य अवबोधः भवति। अतः पदमेकं वाक्यम् इति रूपेण प्रतिपादितं वर्तते। सर्वत्र व्यवहारे वाक्यादेव अर्थबोधः न तु केवलं पदात्। पदात् इत्युक्ते यत्र
तस्य पदस्य क्रियादिषु अन्वयः नास्ति तस्मिन् अर्थविशेषे तस्य पदस्य शक्तिर्नास्ति। यदि पदमेकं वाक्यम् इत्युक्ते तस्य पदस्य एकस्मिन् वाक्ये शक्तिर्भवति। देवदत्तः इत्युच्यमाने देवदत्तः अस्ति, देवदत्तः गच्छति, देवदत्तः खादति वा प्रसंगात् सम्पूर्णस्य वाक्यस्य अवगति प्रकरणात् भवति इति कृत्वा केवलम् एकं पदम् एव तत्र एवम् एकं तिङ् वाक्यं तिङ् मात्रमेव पचति। देवदत्तः किं करोति इति प्रश्ने पचति इत्युच्यमाने पचति इति वाक्यं देवदत्तः ओदनादिकं पचति इत्यर्थे शक्तिः भवति। पचति इति केवलम् एकं तिङ् मात्रस्य। अतः पदमेकं वाक्यम् इत्यस्य विषये सम्यक्तया तत्र वाक्यपदीये वाक्यखण्डे प्रतिपादितमस्ति। अतएव अत्र कैयटोपि तथैव वक्ति यत् वाक्यमेव मुख्यः शब्दः वाक्यार्थः एव मुख्यः शब्दार्थः। तो सादृश्यत्वान्वय व्यतिरेको सादृश्यत्वान्वय कल्पितौ अर्थात तत्र अन्वय व्यतिरेकाभ्यां कल्पितः यः अर्थः तत्र तस्मिन् अर्थे तस्य पदस्य तत्र तस्य अर्थस्य पदे आरोप अर्थवान् यः शब्दः तस्य अर्थवत्वम् आदाय तस्य प्रातिसंज्ञादि कार्यं भवति कल्पनया। अतः वाक्यमेव मुख्यं भवति। तत्र पदे या अर्थवत्ता यश्च तत्र प्रकृतित्वं यच्च तत्र प्रत्ययत्वं तत्सर्वं कल्पितमेव। तत्र अन्वय व्यतिरेकाभ्यामेव कल्पितः यः अर्थः तस्मिन् अर्थे तस्य पदस्य शक्तिमत्वा आरोपितां शक्तिं अर्थवत्वं परिकल्प्य तस्मात् व्याकरण संबंधी यत् कार्यं तद्विधीयते इति कथयति। तत्र प्रदीपकारः सादृश्यत्वान्वय व्यतिरेको कल्पितो लाघवार्थम् आश्रित्य पद पदार्थ व्यवस्थापनं क्रियते एवं वाक्येन। कथम् एतत् क्रियते? वाक्यस्यैव सम्पूर्ण संव्याख्यानं भवतु नाम। यद्यपि तत्र व्याकरणशास्त्रे पक्षद्वयम् आश्रितम्, पदान्वाख्यानपक्षः वाक्यान्वाख्यानपक्षः, किन्तु लाघवात् पदान्वाख्यानपक्षः एव तत्र आश्रितः वर्तते इति स्मारयति प्रदीपकारः। प्रतिवाक्यं व्युत्पत्त्यसंभवात् शब्दव्यवहाराभाव प्रसंगात्। तो प्रतिवाक्यं व्युत्पत्त्यसंभवात् प्रत्येकं वाक्यस्य तत् व्युत्पादनं सम्यक्तया न कर्तुं शक्यते। एकस्यै पदस्य लक्षाधिकेषु वाक्येषु प्रयोगदर्शनात् तत्र लाघवं पदान्वाख्यानं गौरवावहं वाक्यान्वाख्यानं क्वचित् आवश्यके वाक्यान्वाख्यानपक्षः आश्रीयते, किन्तु सर्वत्र पदान्वाख्यानपक्षः एव वरीयान् वर्तते, ज्यायान् वर्तते। अस्मात् हेतोः प्रतिवाक्यं व्युत्पत्त्यसंभवात् नाम व्युत्पादनस्य असंभवात् नाम दुस्संभवात्। यतोहि क्वचित् वाक्यान्वाख्यानपक्षः आस्यात्, अतः असंभव इति वक्तुं न शक्यते। असंभवतो दुस्संभवत्वात् या दुर्निरूपितत्वात् शब्दव्यवहाराभाव प्रसंगात् सर्वत्र तादृश वाक्यस्य व्यवहारः तत्र व्युत्पत्तिं विधाय न कर्तुं शक्यते इत्यर्थः। तत्र पदान्वाख्यानपक्षः एव ज्यायान् वर्तते इति समाहितं प्रदीपकारेण तस्यैव व्याख्यानं भगवता नागेशेनापि विहितम्। अस्तु, अत्र अग्रे विचारः जायते किं करणीयं तर्हि। अर्थात्
अत्र तु किञ्चित् वाक्यं नूतनं वाक्यं वाक्यस्य प्रातिपदिकसंज्ञा निषेधकं नास्ति। तर्हि तादृशवाक्य विशेषः अत्र उपदेष्टव्यो वा वक्तव्यो वा इति प्रश्नं विदधाति भाष्यकारः न वक्तव्यः। तो प्रायः इत्थं भाष्योक्तिर्जायते कथम अनुच्यमानं गंस्यते इति, किन्तु भाष्यकारः अत्र कथम अनुच्यमानं गंस्यते इति न वक्ति। अत्र वार्तिककारः आगच्छति, कथयति एतस्य समाधानं तु भगवता पाणिनिना एव विहितं वर्तते, पृथक्तया अस्माभिः न किमपि समाधेयम्। किंच समाधानं वर्तते भगवतः पाणिनेः अर्थवत् समुदायानां समासग्रहणं नियमार्थम् इति तत्र विचारः भवति। ये अर्थवत् समुदायः एवं भूताः वाक्यरूपाः सन्ति तेषां प्रातिपदिक संज्ञा न भवति। कारणं तत्र कृत्तद्धित समासाश्चेति सूत्रे समासग्रहणं तत्र नियमार्थम्। एतस्मिन् विषये तत्र तत्र ग्रन्थेषु प्रतिपादितं वर्तते यत् यत्र संघाते पूर्वभागः पदं तस्य चेत् प्रातिपदिक संज्ञा तर्हि समासस्यैव तेन वाक्यस्य न इति सिद्धान्तकौमुद्याम् अन्यत्र च तथा प्रतिपादितं वर्तते। तदपि यत् कथनं वर्तते तत् एतत् भाष्यानुसारिमेव सारि एव अर्थवत् समुदायानां समासग्रहणं नियमार्थं भविष्यति। समास एव अर्थवत् समुदायानां प्रातिपदिक संज्ञा भवति नान्यः। अर्थवत् समुदायानां अर्थवतां समुदायानां प्रातिपदिक संज्ञा चेत् तर्हि समासस्यैव न तु अन्यस्य। भाष्यपंक्तिः का वर्तते? समास एव अर्थवतां समुदायानां प्रातिपदिक संज्ञा, समासे एव अर्थवतां समुदायानां प्रातिपदिक संज्ञा भवति, नान्य अन्यत्र न भवति। समास व्यतिरिक्तानां अर्थवतां समुदायानां प्रातिपदिक संज्ञा न भवति। तो समास व्यतिरिक्ताः अर्थवत् समुदायाः पद समुदायाः के सन्ति? कुत्र सन्ति? कुत्र भवति? तो वाक्यानि सन्ति। वाक्यानि अपि अर्थवतां समुदाय रूपाणि भवन्ति। फलतः अर्थवत् समुदायानां वाक्यानां प्रातिपदिक संज्ञा न भवति अनेन नियमेन। यद्यपि अत्र प्रश्नः भवति, भवतां कथनं वर्तते यत् अर्थवतां समुदायानां प्रातिपदिक संज्ञा चेत् तर्हि समासस्यैव नान्यस्य। तो यदि एवं नियमः क्रियते तर्हि यथा प्रकृति प्रत्यय समुदायः, प्रकृति प्रत्यय समुदायः तत्र कश्चन प्रकृत्यर्थः भवति, कश्चन प्रत्यार्थः भवति। तो प्रकृति प्रत्यय समुदायोपि अर्थवत् समुदायो जायते। तो एवं रीत्या प्रकृति प्रत्यय समुदाय प्रातिपदिक संज्ञा न भवितुमर्हति। अत्र प्रश्नः भवितुमर्हति, प्रकृति प्रत्यय यः समुदायः स च तु प्रत्ययान्त तदादि भवति। तर्हि प्रत्ययान्त तदादि भिन्नस्यैव प्रातिपदिक संज्ञायाः विचारात् अत्र स्वयमेव तत्र प्रातिपदिक संज्ञा न भवति। पूर्वमेव एतस्मिन् विषये विचारः सञ्जातः।
तर्हि भाष्यकारस्य यत् कथनं यदि नियमः क्रियते प्रकृतिप्रत्ययसमुदायस्य प्रातिपदिकसंज्ञा न प्राप्नोति इति उचितं तु न प्रतिभाति। किन्तु एवं भूताः अपि प्रकृतिप्रत्ययसमुदायाः सन्ति यत्र प्रत्ययान्त तदादि इति स्वरूपं न प्रतिपद्यते। एवं भूताः प्रकृतिप्रत्ययसमुदायाः के सन्ति? ये च प्रत्ययाः प्रकृतेः प्राक् भवन्ति अथवा प्रकृतेः अभ्यन्तरे भवन्ति। यथा बहुच प्रत्ययः, बहुच प्रत्ययः प्रकृतेः प्राक् भवन्ति। अकच प्रत्ययः प्रकृति घटकात् टेः पूर्वं प्रवर्तते। तो अत्र बहुज प्रत्यय विशिष्टः यथा बहुपटुः बहुपटवः इति एवं तत्र उच्चैः शब्दः नीचैः शब्दः सः अव्ययः। तो अव्यय सर्वनाम्नाम् अकच प्राक्टेः इति रीत्या अत्र अकच प्रत्यय सति उच्चकैस् नीचकैस् इति जायते। एतेषां प्रातिपदिकसंज्ञा न स्यात्। यतो अर्थवत् समुदायः भवति, अर्थवत् समुदायस्य अत्र बहुपटु इत्यस्य उच्चकैस् इत्यस्य नीचकैस् इत्यस्य एतेषां प्रातिपदिकसंज्ञा न भवितुमर्हति। तर्हि नियमे सति अयम् अव्याप्तिदोषः तस्य निवारणाय कश्चन यत्नः करणीयः, अत्र दोषः न भवेदिति। प्रश्नः भवति यस्मिन् क्रियमाणे कश्चन गुणः अथवा दोषो वा जायते तत्रैव निषेधस्य विधानस्य च विषये तत्र विचारः कर्तुं शक्यते। यत्र विधानेऽपि न कश्चन दोषः न च गुणः तत्र विचारः न भवति। अतएव भाष्यकारः तत्र आक्षिपति किं पुनरत्र प्रातिपदिकसंज्ञया प्रार्थते। बहुपटु इति शब्दस्य प्रातिपदिकसंज्ञा भवेदेव, उच्चकैस् इत्यस्य प्रातिपदिकसंज्ञा भवेत्, नीचकैस् इत्यस्य प्रातिपदिकसंज्ञा भवेत्। तो प्रातिपदिकसंज्ञया अत्र किं क्रियेत, कस्य विधानम् अत्र अभिलषितं वर्तते, यस्मात् तादृशः व्यवहारः कर्तुं शक्यते। किं पुनरत्र प्रातिपदिकसंज्ञा क्रियते। अत्र उच्यते प्रातिपदिकादिति स्वाद्युत्पत्तिर्यथा स्यादिति। प्रातिपदिकसंज्ञायाः तत्र प्रयोजनद्वयं सामान्येन भवति। प्रथमं प्रयोजनं भवति स्वाद्युत्पत्ति, द्वितीयं प्रयोजनं भवति स्वरविधानम् इति प्रयोजनद्वयम् आयाति। तत्र प्रथमं प्रयोजनं भाष्यकारः पूर्वं प्रस्तौति। प्रातिपदिकादिति स्वाद्युत्पत्तिर्यथा स्यात्। प्रातिपदिकात् स्वाद्युत्पत्तिर्भवति। अत्र भाष्यकारः यादृशं व्याख्यानं कृतवान् तत्रैव कैयटः वदति इतरो बहुपटवः इति न सिद्ध्यति इति मन्यमानः प्रातिपदिकादित्या। बहुपटवः इत्यत्रापि न सिद्ध्यति इत्यर्थम् अत्र बहुपटवः इतरः बहुपटवः इति न सिद्ध्यति मन्यमानः प्रातिपदिकात् इति स्वाद्युत्पत्तिर्यथा इति रूपेण तादृशं व्यवहारं कृतवान्।
अत्रापि भाष्यकारः समादधाति नैष दोषः, अत्र दोषः नास्ति। यथैव अत्र अप्रातिपदिकासुत्पत्तिर्न भवति एवं लुगपि न भविष्यति। तत्र या एव असौ अंतर्वर्तनी विभक्ति तस्या एव श्रवणं भविष्यति। कारणं किमस्ति? यत् बहुच प्रत्ययः यः वर्तते सः तद्धित प्रत्ययः, अकच प्रत्ययः वर्तते सोऽपि तद्धित प्रत्ययः। सुबन्तात् तद्धितोत्पत्तिः इति रीत्या अत्र बहुत विवक्षायाम् अत्र बहुच प्रत्ययः एवं अत्रापि उच्चकैः नीचकैः इत्यत्रापि अकच प्रत्ययः। तत्र अप्रातिपदिका सुबुत्पत्तिर्न भवति एवं यदा सुबुत्पत्तिर्न भवति तदा लुगपि न भवति। तर्हि विभक्तेः श्रवणं कथं स्यात्? तत्र या एव असौ अंतर्वर्तनी विभक्ति, अत्र अंतर्वर्तनी या विभक्ति भवति तस्या एव श्रवणं भविष्यति। तात्पर्यं किम् अस्ति? यथा अत्र बहुपटवः इत्यत्र तत्र अग्रे वदामः, यतोहि तत्र भिन्नः विचारः साम्प्रतं तथैव क्रियते। अत्र किम् अस्ति? अग्रे तत्र विचारः भविष्यति। तत्र कथयति अंतर्वर्तनी या विभक्ति तस्या एव श्रवणं भविष्यति इति तत्र पूर्वपक्षिणा उक्तं वर्तते। तत्र उच्यते उत्तरपक्षिणा नैवं शक्यम्, एवं नास्ति। अंतर्विभक्ति व्यक्ति तस्यापि श्रवणं भविष्यति, अतः नवदोषः इति न वक्तुं शक्यते। कथं? स्वरे दोषः स्यात्। बहुपटव इत्येव स्वरः स्यात्, बहुपटव इति च इष्यते। पठिष्यति हि आचार्यः चितः सप्रकृतेर्बहवजकर्थम् इति तस्यां पुनर्लुप्तायां या अन्या विभक्ति उत्पद्ये तस्याः प्रकृत्यनेकादेशत्वात् अन्तोदात्तत्वं न भविष्यति। कारणं किम्? किञ्च एतस्य भाष्यस्य तात्पर्यम् आयाति, विचारयामः। अत्र यदा अंतर्वर्तनी विभक्तिमादाय तस्याः श्रवणं भवति इति उच्यते, तदा बहुपटवः इत्यत्र किं स्यात्? यतोहि तत्र पटु शब्दात् बहुच प्रत्ययः क्रियते, बहुपटु इति भवति। प्रातिपदिक संज्ञायां जातां तत्र जस् विभक्तिर्जायते, बहुपटु जस् इति भवति। अथवा बहुत्वविवक्षायां पटवः इत्यत्र अच् प्रत्ययः क्रियते, तत्र बहुपटव इति भवति। अत्र विभक्तेः श्रवणं जायते। किं स्यात् अत्र चितः सप्रकृतेर्बहुवचकर्थम् इत्यस्य कथनात् अत्र बहुपटव इति समुदायस्य ग्रहणं स्यात्। तेन किं स्यात्? वकार घटकः अकारः उदात्तः स्यात् चितः इति सूत्रेण। यतो अन्तोदात्तं विदधात् चितः इति सूत्रम्। फलतः अत्र बहुपटवा इत्यत्र वकार घटकः अकारः स्यात्। इष्यते तु टकार घटकः उदात्तः स्यात्। यदा अत्र प्रातिपदिक संज्ञा क्रियते, प्रातिपदिकः तत्र सुबोधात् प्रातिपदिकयोः इति सूत्रेण लुक् जायते, बहुपटु इति शब्दः भवति। प्रातिपदिकत्वात् जस् विभक्तिर्जायते। जस् इत्यत्र अनुबन्धलोपे बहुपटु अश् इत्यवस्थायाम् अस् घटकः यः हकारः अनुदात्तो सुप्पितौ इति सूत्रेण सः अनुदात्तः भवति। बहुपटु इति तत्र चितः इति सूत्रेण अन्तोदात्ते तत्र उ घटकः उकार टु इत्यत्र उकारः उदात्तः भवति। गुणे अवादेशे सति यस्य स्थाने यः आदेशः
तत्स्वरकः एव भवति। अतः अत्र यह ओकारः तत्स्थाने यह अव आदेशः, तो अवघटकः यह अकारः सोऽपि उदात्तः स्यात्। तो बहुपटव अस् इत्यवस्थायां वर्ण सम्मेलने सति सकारस्य ऋत्व विसर्गे बहुपटवः इत्यत्र ट घटकः अकारः उदात्तः भवति, व घटकः अकारः अनुदात्तः भवति। उदात्ताद् अनुदात्तः स्वरितः इति सूत्रेण सस्वरितः जायते। एव रेपण स्वर विषय तत्र विचारः। तो यदा तत्र अंतर्वर्तनी विभक्ति श्रूयते इति उच्यते तदा वकार घटकः अकारः उदात्तः स्यात् चितः इति सूत्रेण। यदा प्रातिपदिका शुभ लिखित पुनः जस् विभक्तौ सत्यां स्वर भवति, स्वरः विधीयते, तदा ट घटकः अकारः उदात्तः सति वकार घटकः यह अकारः यस्य पूर्वम् अनुदात्तः भवति स च उदात्ताद् अनुदात्तः स्वरितः इत्यनेन स्वरितः जायते। एवमेव तत्र स्वर व्यवस्था जायते। तो अतः भाष्यकारः कथयति नैवं शक्यं स्वरे दोषः स्यात् बहुपटवः इत्यत्र। यद्यपि उच्चकैः नीचकैः इत्यत्र तु न दोषः, यतोहि तत् अव्ययम्, तत्र युक्तिर्न क्रियते। तत्रापि तत्र उच्चकैः इत्यत्रापि तत्र उच्चकैः इत्यत्रापि तत्रापि यतोहि उच्चकै इति अन्तोदात्तः स्यात् कै इति चितः इति सूत्रेण। सप्रकृतिकस्य ग्रहणं तत् प्रकृतिः सम्पूर्णा भवति उच्चकैः इति, तस्य अन्तोदात्तता स्यात्। पक्षद्वयेपि तत्र अन्तोदात्ता भवितुमर्हति, किन्तु बहुपटवः इत्यत्र स्वरदोषः स्यात्। अतएव भाष्यकारेण बहुपटवः इत्यस्यैव विचारः कृतः वर्तते, उच्चकैः इत्यत्र कश्चन विचारः नैव जातः। अतः चिते सप्रकृतेर्बहुवकाजार्थम् इति तस्यां पुनर्लुप्तायां या अन्याभियुक्ति उत्पद्यते तस्याः प्रकृत्यनेकदेशत्वात् अन्तोदात्तत्वं न भविष्यति, अन्तोदात्तता न स्यात्। एवं रूपेण विचारः अत्र जातः। अग्रेपि भूयान् विचारः अत्र वर्तते, यतो एतस्मिन् सूत्रे बृहत् व्याख्यानं भाष्यस्य भवति। समयस्य तत्र सत्त्वात् अत्रैव विरम्यते। श्वः एतस्मिन् विषये अपरोपि विचारः भविता। भवद्भ्यः सर्वेभ्यः नमस्कारं विधाय प्रणम्य च अत्रैव विरम्यते। जयतु संस्कृतं, जयतु भारतम्।